अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनि तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। मुण्डनं कौपीनं भस्मं योगपट्टं च धारयन् शैलीशृङ्गी तथा मुद्रा दण्डपात्रजिनासनं कन्थादौ पञ्च आधारी कण्ठमालां च पादुकां कर्णकुण्डलधारी च सिद्धो हि भ्रमते महिं। दत्तात्रेयो महादेवो विष्णुरूपो महेश्वरा स्मरणात् सर्वपापानि नश्यन्ते नात्र संशयः। मातापुरनिवासी च देवो दत्तात्रेयो मुनिः नित्यस्नानं प्रकुरुते भागीरथ्यां दिने दिने। दत्तात्रेयो हरिसाक्षात् वसन्ते शय्यापर्वते भक्तानां वरदो नित्यं सह देवश्चिन्तितं मया। नागहारधरो देवो मुक्तादिसमन्विता पुष्पमालाधरो देवो सह देवो वरदो मम। अत्रिजो देवदेवेशो मातुर्लिङ्गधर प्रभु सर्वसौभाग्ययुक्तश्च भक्तानां वरदः सदा। श्रीदत्तस्तोत्रं सम्पूर्णम्।